ओम अथ श्री विष्णु अष्टाविंशति नाम स्तोत्रम किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्षु केशव मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्यमेकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्यमेकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्यमेकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्षु केशव मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्यमेकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम्
अनंतं कृष्ण गोपालं जपतो नास्ति पातकम् गवाम कोटि प्रदानस्य अश्वमेध शतस्य च कन्यादान सहस्राणां फलं प्राप्नोति मानवा अमायां वा पौर्णमास्यमेकादश्यां तथैव च संध्या काले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनंतं कृष्ण गोपालं जपतो नास्ति पातकम् गवाम कोटि प्रदानस्य अश्वमेध शतस्य च कन्यादान सहस्राणां फलं प्राप्नोति मानवा अमायां वा पौर्णमास्यमेकादश्यां तथैव च संध्या काले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चच्चु केशव मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमम् विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनंतं कृष्ण गोपालं जपतो नास्ति पातकम् गवाम कोटि प्रदानस्य अश्वमेध शतस्य च कन्यादान सहस्राणां फलं प्राप्नोति मानवा अमायां वा पौर्णमास्यमेकादश्यां तथैव च संध्या काले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनंतं कृष्ण गोपालं जपतो नास्ति पातकम् गवाम कोटि प्रदानस्य अश्वमेध शतस्य च कन्यादान सहस्राणां फलं प्राप्नोति मानवा अमायां वा पौर्णमास्यमेकादश्यां तथैव च संध्या काले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनंतं कृष्ण गोपालं जपतो नास्ति पातकम् गवाम कोटि प्रदानस्य अश्वमेध शतस्य च कन्यादान सहस्राणां फलं प्राप्नोति मानवा अमायां वा पौर्णमास्यमेकादश्यां तथैव च संध्या काले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चच्चु केशव मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं
गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्यमेकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्यमेकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्यमेकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते